श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तडितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो नतजलदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्यांस्तदातिष्ठेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थः प्रकाश्यते। श्रीमद्वेदान्तदीपे तृतीयः साधनाध्यायः, तत्र चतुर्थः अंगपादः। तत्र प्रथमम् अधिकरणं पुरुषार्थाधिकरणं। तत्र कर्मांगाकात् उपासनादेव परमपुरुषार्थ प्राप्तिः, न तु विद्यांगकात् कर्मणः। कर्मणः परस्तात् पुरुषार्थावाप्तिर्न, अपि तु उपासनादेव। तच्च उपासनं कर्मांगकम् उपासनं, कर्म इत्याकारकम् उपासनस्य कृते अंगं भवति इति एतस्मिन् अधिकरणे साध्यते। तत्र पुरुषार्थोतः शब्दादिति बादरायणः शेषत्वात् पुरुषार्थवादो यथान्येष्विति जैमिनिः आचारदर्शनात् तच्छ्रुतेः समन्वारम्भणात् तद्वतो विधानात् नियमात् अधिकोपदेशात् तु बादरायणस्यैवं दर्शनात् तुल्यन्तु दर्शनम् असार्वत्रिकी विभागशतवत् अध्ययनमात्रवतः नाविशेषात् स्तुतये अनुमतिर्वा कामकारेण चैके उपमर्दञ्च ऊर्ध्वरेतस्तु च शब्दे हि परामर्शञ्चैमिति रचोदनाच्च अपवदति हि अनुष्ठेयं बादरायणः साम्यश्रुतेः विधिर्वाधारणवत् इति 20 सूत्रात्मकम् इदं पुरुषार्थाधिकरणं किञ्चित् बृहदधिकरणम्। तदत्र पुरुषार्थाधिकरणे उपासनादेव पुरुषार्थस्य प्राप्तिः, तत्रापि परमपुरुषार्थस्य प्राप्तिः नाम मोक्षस्य प्राप्तिः। कर्मांगकाद् उपासनादेव, कर्मणः परस्तात् न भवति। कर्मानुष्ठानात् परमपुरुषावाप्तिः न। विद्या यद्यपि तत्र कर्म अंगं भवेत्, विद्यांगकात् कर्मणः परस्तात् न भवति, प्रत्युत कर्मांगका विद्यायाः परस्तात् एव, नाम उपासनपरस्तात् एव। अतः कर्मांगक विद्यातः पुरुषार्थावाप्तिः, न तु विद्यांगक कर्मणः परस्तात् पुरुषार्थावाप्तिः इति अत्र साध्यते। तदादौ अस्य अधिकरणस्य पारायणम्।
किं विद्यातः पुरुषार्थः उत कर्मणः इति संशयः। कर्मणः इति पूर्वः पक्षः। कर्माङ्गकत्वाद् विद्यायाः कर्मसु कर्तृभूतप्रत्यगात्मनो याथात्म्यप्रतिपादनपराणि वेदान्तवाक्यानि विद्यायाः कर्माङ्गत्वञ्च यदेव विद्यया करोति तदेव वीर्यवत्तरं भवति इति श्रुत्यैव अवगम्यते। न च प्रकृतोद्गीतोपासनविषयत्वमस्य वक्तुं शक्यते। यदेव विद्यया करोति इति श्रुत्यैव सर्वकर्मसु विद्यायाः विनियुक्तत्वात्। श्रुतिश्च प्रकरणात् बलीयसी। विद्यायाः कर्माङ्गत्वं कथम् इत्यपेक्षायां तत्त्वमसि अयमात्मा ब्रह्म इति सामानाधिकरण्येन कर्माङ्गभूतकर्तृयाथात्म्य अनुसन्धानद्वारेण विद्यायाः कर्माङ्गत्वम् इत्यवगम्यते। अतः कर्तृसंस्कारत्वात् ब्रह्मविद्यायाः कर्मण एव पुरुषार्थः। तत्र फलश्रुतिः अर्थवादः स्यात्। विद्यायाः कर्माङ्गत्वे भूयांसि लिङ्गानि च दृश्यन्ते सर्ववेदान्तेषु। राद्धान्तस्तु कर्मसु कर्तुः प्रत्यगात्मनः अर्थान्तरभूतस्य स्वसङ्कल्पकृत जगदुदयविभवलयलीलस्य निखिलहेयप्रत्यनीककल्याणैकतानानन्दैकस्वरूपस्य सर्वेश्वरस्य सत्यसङ्कल्पस्य करणाधिपरूपप्रत्यगात्माधिपस्य वेद्यस्य वेदनरूपायाः विद्यायाः ब्रह्मविदाप्नोति परम् इत्यादिषु ब्रह्मप्राप्तिरूपफलोपदेशात् विद्यातः एव फलम्। यदेव विद्यया करोति इति श्रुतिः प्रसिद्धवन्निर्देशात्। प्रसिद्धिश्च प्रकृतोद्गीतोपासनस्यैव इति प्रस्तुतोद्गीतोपासनविशेषनिष्ठा। तत्त्वमसि इति सामानाधिकरण्यञ्च तच्छब्दनिर्दिष्टस्वसङ्कल्पकृतजगज्जन्मस्थितिध्वंसादिकस्य परस्य ब्रह्मणो न जीवस्वरूपपरत्वम् अपितु जगत्कारणस्य ब्रह्मणः जीवशरीरकतया जीवस्य आत्मत्वपरम् इति अधिकन्तु भेदनिर्देशात् इत्यादिषु उक्तम्। य आत्मनि तिष्ठन् यस्यात्मा शरीरम् इति च प्रत्यगात्मनः आत्मत्वं परस्य ब्रह्मणः श्रुत्यन्तरे व्यक्तम्। सूत्रार्थस्तु पुरुषार्थः अतः विद्यातः शब्दात् कुतः ब्रह्मविदाप्नोति परम् इति शब्दात् इति बादरायणः। शेषत्वात् पुरुषार्थवादो यथान्येष्विति जैमिनिः। तत्त्वमसीत्यादि सामानाधिकरण्येन ब्रह्मणः कर्मसु कर्तृस्वरूपत्वावगमात् विद्यायाः कर्तृसंस्कारद्वारेण कर्मशेषत्वात् तत्र पुरुषार्थवादः अर्थवादमात्रम्। यथा अन्येषु द्रव्यसंस्कारादिषु इति जैमिनिराचार्यो मन्यते। आचारदर्शनात् इतश्च विद्याकर्माङ्गम् ब्रह्मविदाम् आचारो हि कर्मप्रधानो दृश्यते। यथा अश्वपतिः केकयः ब्रह्मविदग्रेसरः यक्ष्यमाणो हवै भगवन्तोऽहमस्मि इत्याह। कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः इति च स्मर्यते। लिङ्गमिदं प्राप्तिरुच्यताम् इत्यत्र लिङ्गमिदं
प्राप्तिरुच्यताम् इत्यत्राह तच्छ्रुतेः यदेव विद्यया करोति इत्यादिकायाः श्रुतेः विद्यायाः कर्माङ्गत्वमवगम्यते न च दुर्बलेन प्रकरणेन श्रुतिः विद्यासामान्यविषयः उद्गीतोपासनविशेषे व्यवस्थाप्यते समन्वारम्भणात् तं विद्याकर्मणि समन्वारभेते इति कर्म विद्याकर्मणोः एकस्मिन् पुरुषे साहित्यञ्च विद्यायाः कर्माङ्गत्वे सत्येव भवति तद्वतो विधानात् विद्यावतः कर्मविधानाच्च विद्याकर्माङ्गम् आचार्यकुलाद्वेदमधीत्याभिसमावृत्य यथा विधानं गुरोः कर्मातिशेषेण अभिसमावृत्य कुटुम्बे इत्यादिना अध्ययनवतः कर्माणि विदधत् अर्थावबोधपर्यन्तत्वात् अध्ययनस्य विद्यावतः एव कर्माणि विदधाति इत्यवगम्यते नियमात् कुर्वन्नेवेह कर्माणि जिजीविषेच्छतकं समाः इति आत्मविदाम् आयुषः कर्मसु नियमदर्शनाच्च कर्मण एव पुरुषार्थः न विद्यातः इत्यवगम्यते अतश्च विद्याकर्माङ्गम् अधिकोपदेशात्तु बादरायणस्यैवं दर्शनात् तद्दर्शनात् तु शब्दात् पक्षो व्यावृत्तः बादरायणस्यैवं विद्यातः फलम् इति मतम् कुतः अधिकोपदेशात् कर्मकर्तुः प्रत्यगात्मनो अधिकस्य अर्थान्तरभूतस्य वेद्यस्य वेदनभूतविद्यायाः फलसाधनत्वोपदेशात् तद्दर्शनात् दृश्यते च वेदान्तवाक्ये अधिकविषयत्वं विद्यायाः एवमेव हि तदैक्षत बहुस्यां प्रजायेया इति सो कामयता बहुस्यां प्रजायेया इत्यादिषु च बहुभवनसङ्कल्पपूर्वकसृष्ट्यादेः कर्तुः सर्वेश्वरस्य करणाधिपाधिपस्य अनवधिकातिशयज्ञानानन्दैकस्वरूपस्य निखिलहेयप्रत्यनीकस्य वेद्यस्य विद्या ब्रह्मप्राप्तिफलाय विधीयते तुल्यन्तु दर्शनात् विद्यायाः प्रधानत्वेपि ब्रह्मविदाम् आचारदर्शनं तुल्यम् कर्मणामनाचारदर्शनमप्यस्ति इत्यर्थः ऋषयः कावशेयाः किमर्था वयमध्येष्यामहे किमर्था वयमध्येयक्ष्यामहे इत्यादौ कर्मानुष्ठानदर्शनं तु फलाभिसन्धिरहितस्य कर्मणो विद्याङ्गत्वम् त्यागस्तु फलाभिसन्धियुक्तस्य विद्याविरोधित्वात् इत्यभिप्रायः असार्वत्रिकी यदेव विद्यया करोति इति श्रुतिः सर्वविद्यायाः कर्माङ्गत्वं विदधाति इत्येतत् असङ्गतम् अत्र विद्याशब्दाभिहिता तु न सार्वत्रिकी अपि तु उद्गीतविद्या यत्करोति तद्विद्यया इति नैव पदान्वयः अपि तु यदेव विद्यया करोति तदेव वीर्यवत्तरम् इति विद्यया क्रियमाणस्य अन्यतोऽवगतस्य वीर्यवत्तरत्वं वीर्यवत्तरत्वं प्रति साधनभावोऽवगम्यते यदेव इति प्रसिद्धवन्निर्देशात् अन्यतोऽवगतिर्हि उद्गीतमुपासीता इति सन्निहितोद्गीतविद्यायाः विभागशतवत्
तं विद्याकर्मणि समन्वारभेते इत्यत्र विद्या च स्वस्मै फलाय कर्म च स्वस्मै फलाय अन्वारभेते अन्वारभते इति विभागो द्रष्टव्यः। यतः विद्याकर्मणोः अभिन्नफलत्वमुक्तं शतवत् यथा क्षेत्ररत्नविक्रयिणीं शतद्वयमन्वेति क्षेत्ररत्नविक्रयिणं शतद्वयमन्वेति इत्युक्ते क्षेत्रार्थं शतं रत्नार्थं शतम् इति विभागो अवगम्यते। तद्वत् वेदमधीत्य अध्ययनमात्रवतः वेदमधीत्य इति अध्ययनमात्रवतः एव कर्मविधानात् अनेन विद्यायाः न कर्माङ्गत्वमवगतम्। अध्ययनविधिर्हि आधानवत् नियमवत् अक्षरराशिग्रहणमात्रे पर्यवस्यति। गृहीतस्य स्वाध्यायस्य फलवदर्थावबोधित्वदर्शनात् तन्निर्णयफलमीमांसाश्रवणे अधीतवेदः पुरुषः स्वयमेव प्रवर्तते। अर्थावबोधपर्यन्तत्वेऽपि अर्थज्ञानात् अर्थान्तरभूता स्मृतिप्रत्ययावृत्तिरूपा विद्यात् उपासीता इति शास्त्रविहिता विद्या न कर्माङ्गम् नाविशेषात् कुर्वन्नेवेह कर्माणि इति ब्रह्मविदाम् आयुषः कर्मणि नियमो दृश्यते इत्येतत् न सम्भवति। अविशेषात् विदुष एव इति विशेषाभावात्। किमिति अविदुषो न स्यात्। विदुषस्तु आप्रयाणात् उपासनानुवृत्तिदर्शनात् अर्थस्वभावात् विदुष एवेति अभिप्रायः। स्तुतयेऽनुमतिर्वा वा शब्दो अवधारणे स्तुतये एव ईशावास्यमिदं सर्वम् इति विद्याप्रकरणात् विद्यास्तुतये कर्मानुमतिरेव। विद्यामाहात्म्यात् सर्वदा कर्माणि कुर्वन्नपि तैः न लिप्यते इति हि स्तुता भवति विद्या। वाक्यशेषे च न कर्म लिप्यते नरे इति श्रूयते। कामकारेण चैके एके शाखिनः कामकारेण च विद्यानिष्ठस्य गार्हस्थ्यत्यागम् अधीयते। किं प्रजया करिष्यामो येषां नोऽयमात्मायल्लोकः इति गार्हस्थ्य कर्मत्यागं ब्रुवद्वाक्यं विद्याप्रधानम् इति दर्शयति। उपमर्दञ्च विद्यया सर्वकर्मोपमर्दञ्च विधीयते। क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे इति। तत् विद्यायाः कर्माङ्गत्वे न सङ्गच्छते। ऊर्ध्वरेतस्तु च शब्दे हि ऊर्ध्वरेतस्सु आश्रमेषु ब्रह्मविद्यादर्शनात् तेषु च अग्निहोत्रादिकर्माभावात् न विद्याकर्माङ्गम्। ते च अत्र आश्रमाः सन्त्येव यतो वैदिके शब्दे तेऽपि दृश्यन्ते। त्रयो धर्मस्कन्धाः यज्ञोऽध्ययनं दानम् इति। ये चेमे अरण्ये श्रद्धा तप इत्युपासते। ये तमेव प्रव्राजिनो लोकमिच्छन्तः प्रव्रजन्ति इत्यादौ। यावज्जीवमग्निहोत्रम् इत्यादिका तु श्रुतिः अविरक्तविषया। परामर्शञ्जैमिरचोदनाच्चापवदतिः।
तयो धर्मस्कन्धाः इत्यादिषु येषाम् आश्रमाणाम् अचोदनात् अविधानात् उपासनास्तुत्यर्थं परामर्शम् अनुवादं जैमिनिः आचार्यो मन्यते। अपि च अपवदति श्रुतिः आश्रमान्तरं वीरः वा एष देवानां योऽग्निमुद्वासयते इत्यादिका, अतः ते न सन्त्येव। अनुष्ठेयं बादरायणः साम्यश्रुतेः गृहस्थाश्रमवत् आश्रमान्तरमपि अनुष्ठेयं भगवान् बादरायणो मन्यते। कुतः? तस्यापि तत्साम्यश्रुतेः त्रयो धर्मस्कन्धाः इत्येवमादौ हि सर्वेषाम् आश्रमाणाम् एकरूपं कीर्तनम् विधिर्वा धारणवत् वा शब्दोऽवधारणे विधिरेव। सर्वेषाम् आश्रमाणां विधिरेव अयं धारणवत्। यथा अधस्तात् समिधं धारयन् उद्रवेत् धारयन् अनुद्रवेत् उपरि हि देवेभ्यो धारयति इति अनुवादस्वरूपेऽपि उपरिधारणस्य अप्राप्तत्वेन विधिराश्रीयते। एवं इह आश्रमाणामपि। अतः ऊर्ध्वरेतस्वपि विद्यादर्शनात् विद्यातः पुरुषार्थः इति पुरुषार्थाधिकरणम्। परमपुरुषार्थरूपः मोक्षः कस्मात् प्राप्यते? किं ज्ञानात् उत कर्मणः? ज्ञानान् मोक्षः उत कर्मणः परस्तान् मोक्षः इति। यत्र कर्म परस्तात् मोक्षः इत्युच्यते तदानीं तत्र विद्या अङ्गं भवति। यत्र विद्यातः मोक्षः इत्युच्यते ज्ञानात् उपासनात् मोक्षः इत्युच्यते तदानीं तत्र कर्म उपासनस्य विद्यायाः कृते अङ्गं भवति। नाम कर्माङ्गकविद्यातः परमपुरुषार्थः अथवा विद्याङ्गककर्मणः परस्तात् परमपुरुषार्थरूपो मोक्षः इति संशयः। बहुत्र कर्मप्रधानम् इत्येवं रूपेणापि उच्यते। सत्यं खलु? नित्यनैमित्तिकप्रायश्चित्तादिकं च निखिलं काम्यादिकं च सकलमपि कर्म भगवदाराधनरूपमनुष्ठेयम् इत्येवं रूपेण विद्यमानत्वात् तत्कर्म प्रधानम् इत्येवं रूपेण ज्ञायते। भगवदाराधनरूपम् अनुष्ठेयम् इत्येवं रूपेण उक्तं खलु, तेनैव अस्मत्कृते अस्माकं सिद्धान्तः स्पष्टः भवति। अनुष्ठेयं कर्म कर्तव्यम्, अग्निहोत्रादिकमपि कर्तव्यं, तत्सर्वं भगवदाराधनरूपं भवेत् इति चेत् भगवद्विद्यात्मकं भवेत् इत्येवं रूपेण ज्ञायते एव। तथापि बहुत्र कर्मणः प्रधानरूपेण उपपादनस्य दर्शनात् विद्यायाः अङ्गत्वेन रूपेणापि कथनस्य दर्शनात् यदेव विद्यया करोति इत्युच्यते खलु तत्र सर्वत्रापि अयं संशयः समुत्पन्नो भवति। किं विद्यातः मोक्षः उत कर्मणः परस्तान् मोक्षः इति। स एव अत्र संशयः।
कर्मैव प्रधानं विद्या तत्र अंगं भवति कर्मणः परस्तादेव परमपुरुषार्थरूप मोक्षावाप्तिः इति पूर्वः पक्षः। न विद्यातः एव मोक्षः ज्ञानादेव मोक्षः कर्म तु तत्र अंगं भवति नाम कर्मांगकज्ञानादेव मोक्षः। कर्मानुष्ठानेपि परमपुरुषं परमात्मानं विज्ञाय तदाराधनरूपं करोति चेदेव मोक्षः। अतः तत्रापि विद्या एव प्रधानम् अतः विद्यातः एव मोक्षः इति सिद्धान्तः। अत्र कर्मणः परस्तात् पूर्वपक्षः परस्तादेव मोक्षः इत्येवं रूपेण वदतां पूर्वपक्षिणाम् अयम् अभिप्रायः। कर्मांगत्वाद् विद्यायाः कर्मसु कर्तृभूत प्रत्यगात्मनः याथात्म्य प्रतिपादनपराणि वेदान्तवाक्यानि विद्यायाः कर्मांगत्वं वेदान्तवाक्यानि विद्यायाः कर्मांगत्वञ्च यदेव विद्यया करोति तदेव वीर्योत्तरं भवति इति श्रुत्यैव अवगम्यते। विद्या कर्मणः अंगं भवति। कथं ज्ञायते इति चेत् तत् स्पष्टरूपेण उपपादयन्ति। कर्म इत्यायाति चेत् तत्र कर्ता तु अपेक्षितः एव, कर्ता तु प्रधानः एव, कर्ता तु कः प्रत्यगात्मा। अतः स्पष्टयन्ति कर्मसु कर्तृभूत प्रत्यगात्मनः। कर्मसु कर्म इत्यायाति चेत् तत्र कर्ता भवेदेव, कर्तारं विना न भवति। कर्ता तु प्रत्यगात्मा। यत् प्रत्यगात्मनः याथात्म्य प्रतिपादनपराणि वेदान्तवाक्यानि। कर्मसु कर्तृभूत प्रत्यगात्मनः प्रत्यगात्मा यो वर्तते तत्कृते यथार्थं प्रतिपादयन्ति वेदान्तवाक्यानि। कर्म कर्मणि कर्ता प्रधानभूतः कर्ता यो वर्तते तत्कृते अर्थम् उपपादयति वेदान्तवाक्यानि। किम् अर्थं? यथार्थम् उपपादयति। तद् यथार्थम् उपपादयति, अतः तानि वाक्यानि अपेक्षितानि। नाम ज्ञानं तत्र अपेक्षितं। कस्य कृते? कर्तुः प्रत्यगात्मनः कृते यथार्थ अवबोधनम् अपेक्षितं खलु। तत्कृते एव तत्र वेदान्तवाक्यस्य उपयोगिता। नाम वेदान्तवाक्यात् यत् ज्ञानं भवति तज्ज्ञानं प्राप्य येषः प्रत्यगात्मा कर्म अनुतिष्ठति, अतः कर्मणः परस्तात् पुरुषार्थं प्राप्नोति। अतः विद्या इत्याकारिका ज्ञानम् इत्याकारकं कर्तृद्वारा कर्मणः कृते अङ्गमेव भवति इत्यभिप्रायः। एवं एतत् कथं ज्ञायते इति चेत् स्पष्टरूपेण श्रुतिरेव वदति। श्रुति लिंग वाक्य प्रकरण इत्यादि मध्ये श्रुतिः प्रबलं प्रमाणं, लिंगादिकं तु अनन्तरं प्रमाणं। श्रुतिरेव स्पष्टरूपेण प्रबलं प्रमाणं वदति। यदेव विद्यया करोति करोति, विद्यया करोति ज्ञात्वा करोति। कः करोति? कर्ता करोति। ज्ञात्वा करोति इति चेत् ज्ञानं कर्मणः कृते अङ्गम् इत्येतत् स्पष्टमेव खलु। न यदेव विद्यया करोति इत्याकारकं वाक्यं केवलं तत्र उद्गीतविद्यायाः विषये एव प्रोक्तम्, अतः अन्यत्र नान्वेति इति वक्तुं न शक्यते। यतोहि यदेव विद्यया करोति इत्येव उक्तं, यदेव विद्गीतविद्यया करोति इति नोक्तम्। अतः तदपि अग्रे स्पष्टयति। पश्यतु, विद्यायाः कर्माङ्गत्वञ्च
यदेव विद्यया करोति तदेव वीर्यवर्तनं भवति इति श्रुत्यैव अवगम्यते न च प्रकृतोद्गीत उपासनविषयत्वमस्य वक्तुं शक्यते एतत्तु केवलं प्रकृतं यत् उद्गीत उपासनं तत्कृते एव प्रोक्तम् उद्गीतोपासनं तु कर्माङ्गकम् उपासनं कर्माङ्गक उपासनं भवति उद्गीतम् अतः तत्र उक्तं यदेव विद्यया करोति इति सर्वत्र नान्वेति इति वक्तुं न शक्यते कुतः यदेव विद्यया करोति इति श्रुत्यैव सर्वकर्मसु विद्यायाः विनियुक्तत्वात् यदेव विद्यया करोति इति कर्मसु एव विद्या उक्ता न तु उद्गीत विद्यायाः कृते एतदुक्तम् इति उच्यते तत्र श्रुतिश्च प्रकरणात् बलीयसी श्रुतिरेव अस्ति तत्र प्रकरणं प्रधानरूपेण स्वीकर्तुं न शक्यते श्रुति लिंग वाक्य प्रकरणं प्रकरणं तु आनन्तरिकं प्रमाणं पूर्वं प्रधानं श्रुतिरेव बलीयसी बलीयसी श्रुतिरस्ति चेत् प्रकरणं मिथ्याकारकं दुर्बलं भवति भवान् वदति एतत् प्रकरणे एषा श्रुतिः वर्तते अतः तत्कृते एतद् अङ्गम् इत्येवं रूपेण तत्र उच्यते इति केवलम् उद्गीतप्रकरणे एव विद्यायाः विद्याङ्गत्वं कर्मणः कर्माङ्गत्वं विद्यायाः अन्यत्र नास्ति इति वक्तुं न शक्यते श्रुतिः यत्र आयाति तत्र प्रकरणं मिथ्याकारकं दुर्बलं भवति अतः स्पष्टयन्ति श्रुत्यैव यदेव विद्ये श्रुतिश्च प्रकरणात् बलीयसी विद्यायाः श्रुतिश्च प्रकरणात् बलीयसी अस्तु विद्यायाः कर्माङ्गत्वं कथं विद्या कर्मणः कृते अङ्गं भवति इति कथम् इत्यपेक्षायां तत्र पश्यन्तु तत्त्वमसि अयमात्मा ब्रह्म इति एषः जानाति कः प्रत्यगात्मा ज्ञात्वा एव कर्मणाम् अनुष्ठानं करोति अज्ञानेन करोति चेत् तत्कृते न भवति अतः तत्त्वमसि अयमात्मा इत्यादि वेदान्तवाक्यानि यानि वर्तन्ते तेषां वाक्यानां परस्तात् एषः यथार्थम् अवगच्छति अवगत्य करोति अतः कर्म इव तत्र प्रधानं कर्मणः परस्तादेव मोक्षः विद्या तु तत्र अङ्गं भवति इति ज्ञायते तत्त्वमसि अयमात्मा ब्रह्म इति सामानाधिकरण्येन तत् त्वं सामानाधिकरण्यम् अयमात्मा ब्रह्म इति सामानाधिकरण्येन कर्माङ्गभूत कर्तृयाथात्म्यानुसन्धानद्वारेण कर्म प्रधानं कर्मणः अङ्गभूतः कर्ता कर्म इत्याकारकं कर्तारं विना न भवति यतः कर्ता तत्र प्रधान अङ्गत्वेन रूपेण वर्तते यत् कर्माङ्गभूतः यथा यः कर्ता वर्तते तत्कृते याथात्म्यानुसन्धानं यथार्थ अनुसन्धानं तत् त्वम् इति अनयोः द्वयोः अपि सामानाधिकरण्येन यथार्थत्व अनुसन्धानं भवति याथार्थ्य अनुसन्धानं एतस्य कृते भवति तद्वारा एषः कर्म अनुतिष्ठति तेन सह पुरुषार्थं प्राप्नोति परमपुरुषार्थं प्राप्नोति अतः विद्यायाः कर्माङ्गत्वम् एतत् सामानाधिकरण्यं यद्वर्तते तद्वारा कर्तृभूत कर्ता यो वर्तते तदीय याथात्म्यज्ञानं वर्तते खलु तद्वारा एतत् अवगम्यते नाम कर्ता यदा यथार्थज्ञानं प्राप्नोति तदानीमेव एषः यत् करोति तत् सफलं भवति अतः यथार्थज्ञानपुरस्सरः अयं कर्ता अनुतिष्ठति इत्येवं रूपेण उक्तत्वात् कर्तृद्वारा विद्यायाः कर्माङ्गत्वं साक्षात् कर्माङ्गत्वमपि नास्ति कर्तृद्वारा एव विद्यायाः कर्माङ्गत्वम् इत्येतदपि अवगम्यते अतः कर्तृसंस्कार पश्यतु विद्यया किं भवति इति चेत् कर्तुः संस्कारो भवति संस्कृतः कर्ता अनुष्ठानं करोति अतः प्राप्नोति अतः ब्रह्मविद्यायाः कर्मणः एव पुरुषार्थः कर्मणः परस्तादेव पुरुषार्थः नाम मोक्षप्राप्तिः नाम कर्मैव परमपुरुषार्थप्राप्तौ साधनं भवति
तत्र तत्र कुत्रचित् तत्र तत्र फलश्रुतिः भवति खलु इति चेत् स तु अर्थवादः, स्तुतिमात्रं तत्। केवलं विद्यायाः कर्माङ्गत्वे भूयांसि लिङ्गानि च दृश्यन्ते। सर्व विद्या इत्याकारिका कर्मणः कृते अङ्गं भवति इत्येतद्विषये बहूनि लिङ्गानि च, बहूनि नाम श्रुतिलिङ्गवाक्यप्रकरणम्, इदं प्रकरणम् उक्तं, श्रुतिरपि अस्ति लिङ्गमपि वर्तते। बहूनि लिङ्गानि, बहूनि हेतूनि, बहवः हेतवः, बहुत्र एतस्य उपपादनं कर्तुं शक्यते इत्यपि अस्माभिः अवगन्तुं शक्यते। ततः सर्ववेदान्तेषु बहुत्र लिङ्गस्यापि दर्शनात्, हेतोः अपि दर्शनात् कर्तृद्वारा विद्या इत्याकारिका कर्माङ्गं भवति इत्येतदेव युक्तम् इति भाति इति पूर्वपक्षिणां प्रबलः अयम् अभिप्रायः। एवञ्चेत् राद्धान्तस्तु पुरुषार्थः विद्यातः एव इति बादरायणः मन्यते। पुरुषार्थोतः शब्दादिति बादरायणः। कुतः? शब्दात् श्रुतेः इत्यर्थः। श्रुतिरेव खलु प्रबलं प्रमाणं। सत्यं, वयमपि श्रुत्या एव एतत् साधयामः। यतोहि श्रुतिः स्पष्टरूपेण ब्रह्मवित् परम् आप्नोति। परं नाम परमपुरुषार्थः मोक्षः। तं कः आप्नोति? एषः आप्नोति। कः? ब्रह्मवित्, ब्रह्मज्ञानी, ब्रह्मवेत्ता। अतः ज्ञानस्यैव प्राधान्यमिति स्पष्टरूपेण ज्ञायते। तत् कथमिति राद्धान्तस्तु कर्मसु कर्तुः प्रत्यगात्मनः अर्थान्तरभूतस्य स्वसङ्कल्पकृतजगदुदयविभवलयलीलस्य निखिलहेयप्रत्यनीककल्याणैकतानन्दायिकस्वरूपस्य सर्वेश्वरस्य सत्यसङ्कल्पस्य करणाधिपरूपप्रत्यगात्माधिपस्य वेद्यस्य वेदनरूपायाः विद्यायाः ब्रह्मविदाप्नोति परम् इत्यादिषु ब्रह्मप्राप्तिरूपफलोपदेशात् विद्यायाः ब्रह्मप्राप्तिरूपफलोपदेशात् वेदनरूपायाः विद्यायाः कुत्र? ब्रह्मविदाप्नोति परं, ब्रह्मवित् परम् आप्नोति, परम् आप्नोति। परप्राप्तिः नाम मोक्षप्राप्तिः। मोक्षप्राप्तिः कस्य कृते भवति इति चेत् यः ब्रह्मवित् तत्कृते भवति। नाम ब्रह्मवेतृत्वमेव ब्रह्मप्राप्तौ साधनम्। ब्रह्मवेतृत्वमिति चेत् ब्रह्मज्ञानं, वेदनञ्च उपासनरूपम् नाम ब्रह्मोपासनं। ब्रह्मोपासनं नाम ब्रह्मविद्या। नाम ब्रह्मविद्यातः एव ब्रह्मप्राप्तिः। नाम कर्मणः परस्तात् ब्रह्मप्राप्तिः न। एकवारं न वदति ब्रह्मविदाप्नोति परं, ब्रह्मवेद ब्रह्मैव भवति। सर्वत्रापि ब्रह्मवेदनस्यैव परमपुरुष ब्रह्मप्राप्तौ साधनरूपेण वदति, उपपादयति। अतः स्पष्टयन्ति सः ब्रह्मप्राप्तिः एव मोक्षः। मोक्षस्य कृते, ब्रह्मप्राप्तिरूपमोक्षस्य कृते किं साधनमिति चेत् वेद्यस्य ज्ञानमेव साधनम्। वेद्यः कः? परमपुरुषः। सः परमपुरुषः वेद्यः कीदृशः? वेद्यस्य वेदरूपायाः विद्यायाः। वेद्यः कः? वेद्यस्य स्वरूपं कीदृशं? किं प्रतिपादयति? वेद्यः सर्वेश्वरः, वेद्यः सत्यसङ्कल्पः, वेद्यः करणाधिपाधिपः,
करणानां यः अधिपः मनः तत्कृतेऽपि अधिपः करणानाञ्च मनस्सहितानाञ्च सर्वेषाम् इन्द्रियाणाम् एकादशानामपि यः अधिपः प्रत्यगात्मा तस्यापि अधिपः अयं परमात्मा सर्वेश्वरः सः हेयप्रत्यनीकः समस्तकल्याणगुणाकरः कल्याणैकतानः तदीयं स्वरूपं तु आनन्दम् अतः आनन्दस्वरूपः सः परमपुरुषः तत्तादृशस्य आनन्दस्वरूपस्य तत्कृते जगदुत्पत्तिस्थितिलयाः लीलारूपाः तदेव जगदुदयविभवलयलीलः जगतः उत्पत्तिः उदयः जगदुदयविभवलय विभवः नाम स्थितिः लयः नाम नाशः तत्सर्वमपि तत्कृते एका क्रीडारूपा सर्वमपि तदीय संकल्पेनैव भवति अयञ्च परमात्मा यः वेत्ता वर्तते अयं प्रत्यगात्मा तदपेक्षया अयं वेद्यः परमात्मा अंतर्यामी पुरुषोत्तमः सर्वेश्वरेश्वरः सर्वथा भिन्नः अर्थान्तरभूतः प्रत्यगात्मनः अर्थान्तरभूतस्य अस्य सर्वेश्वरस्य वेद्यस्य परमपुरुषस्य वेदनरूपा विद्या ज्ञानरूपा विद्या उपासनरूपा विद्या अनवरत अनुसंधानरूपा विद्या तादृशविद्यातः एव ब्रह्मप्राप्तिः तदेव उपपादयति ब्रह्मविदाप्नोति परम् ब्रह्मवेद ब्रह्मैव भवति इत्यादि वाक्यम् इत्यादिषु ब्रह्मप्राप्तिरूप फल उपदेशात् ब्रह्मप्राप्तिरूप फलस्य अवाप्तौ विद्या एव साधनम् इत्येवं रूपेण स्पष्टरूपेण श्रुतौ एव उपदेशात् शब्दादेव इत्यर्थः अतः विद्यातः एव फलम् विद्यातः एव परमपुरुषार्थावाप्तिः ब्रह्मप्राप्तिः परन्तु यदेव विद्यया करोति इति विद्यायाः कर्मणि अंगत्वेन रूपेण उपपादनमस्ति खलु इति श्रुतिः प्रसिद्धवन्निर्देशात् इति श्रुतिः प्रसिद्धवन्निर्देशः नाम यत् करोति तत् सर्वं ज्ञात्वा करोति चेत् सम्यक् भवति इत्येवं रूपेण प्रसिद्धिः लोके अस्ति तद्वदेव अत्रापि उच्यते उद्गीतविद्यायां कुतः उद्गीतविद्या कर्मणः अंगभूता अतः तत्र एतत् प्रसिद्धवन्निर्देशो यो वर्तते तम् उपादाय अनुवादं करोति अत्र उपपादनं करोति अत्र अतः स्पष्टयति प्रसिद्धिश्च कुत्र चेत् प्रकृत उद्गीत उपासनस्यैव प्रकृत प्रसिद्धिः इदानीम् अत्र नाम उद्गीत विद्यायां कर्म अंगरूपेण उक्त उद्गीत विद्यायां तस्य प्राधान्यं वक्तव्यं खलु कर्मणः तत्र तदानीं तु इदं वाक्यम् उपादाय एव वक्तव्यं भवति अतः केवलं तत्रैव अस्य अन्वयः सर्वत्रापि अन्वयो नास्ति यतोहि अन्यत्र सर्वत्रापि कर्मणः अंगत्वेन रूपेण विद्या न प्रोक्ता शाण्डिल्य विद्यायां वा भवतु भूमविद्यायां वा भवतु कुत्रापि कर्मांगरूपेण भूमविद्या कर्मांगरूपेण शाण्डिल्य विद्या इति न प्रतिपादिता केवलम् उद्गीत विद्या एषा कर्मांगरूपेण उपपादिता विद्या अतः तत्प्रकरणस्य प्रसिद्ध्यर्थं तत्र यदेव विद्यया करोति तदेव वीर्यवत्तरं भवति इत्येवं रूपेण उपपादनं कृतं तस्य सर्वत्रापि अन्यासु सर्वत्रापि विद्यासु अन्वयः इति तु न भवति कुतः तत्र सर्वत्रापि कर्मणः प्रसक्तिरेव नास्ति अतः
यत् प्रकृतप्रसिद्धिः एव प्रस्तुत उद्गीत उपासननिष्ठा। प्रस्तुतं या वर्तते उद्गीत उपासन विद्या तत्रैव एषा अन्विता भवति। तत्त्वमसि इति सामानाधिकरण्यञ्च, परन्तु सामानाधिकरण्येन कर्माङ्गभूतकर्तृ याथात्म्य अनुसन्धानद्वारेण इत्युपपादितं खलु। तत्कृते याथात्म्य अनुसन्धानं भवेत्। कर्ता प्रधानरूपेण एव करोति इति ज्ञायते, कर्तारं विना कर्म न भवति। कर्तरि संस्कारः कीदृशः चेत् ज्ञानेन भवति। अतः कर्तृसंस्कारे एव विद्या उपयुक्ता भवति। एवञ्च कर्तृसंस्काररूपेण विद्यमाना विद्या कर्मणः अङ्गमेव खलु अभूत् इति यत् आक्षेपादिकं पूर्वपक्षिभिः उपपाद्यमासीत् तदुपादाय वदति। तत्त्वमसि इति सामानाधिकरण्यञ्च तच्छब्दनिर्दिष्ट स्वसङ्कल्पकृत जगज्जन्मस्थितिध्वंसादिकस्य परस्य ब्रह्मणः न जीवस्वरूपत्वपरं तत् त्वमसि। तत् नाम परं ब्रह्म, हे प्रत्येकं समस्तकल्याणगुणाकरं सर्वमङ्गलविग्रहं तत् त्वमसि इति त्वम् इत्येतेन उच्यमान जीवेन सह समानतां वक्तुं न प्रोक्तं। तत् त्वमसि नाम तत् त्वमसि इति न भवितुमर्हति। तत् त्वदात्मा असि इत्येवं रूपेणैव उपपादयितुम् उक्तं। ततः सामानाधिकरण्यम् इत्याकारकं न जीवस्वरूपत्वपरम् अपितु जगत्कारणस्य ब्रह्मणः जीवशरीरकतया, जीवस्य तव शरीरकतया जीवस्य आत्मपरत्वं, जीवस्य कृते सः अखिलेयप्रत्यनीकः समस्तकल्याणगुणाकरः तच्छब्दवाच्यः आत्मा इत्येतत् उपपादयितुमेव उक्तं। तत् इति तत् कथं ज्ञायते चेत् अधिकं तु भेद किमर्थम् इति चेत् एतत् परं ब्रह्म जीवः भवितुमेव नार्हति। किमर्थम् इति चेत् श्रुतौ एव बहुत्र जीवापेक्षया अधिकरूपेण परमात्मा उपपादितः। एवञ्च जीवापेक्षया अधिकरूपेण उपपादितत्वादेव हेतोः जीवात् परमात्मा भिन्नः अर्थान्तरभूतः इति स्पष्टरूपेण ज्ञायते। अतः अधिकं तु भेदनिर्देशात् इत्यादिषु इदं तु परं ब्रह्म अधिकमेव, कुतः भेदनिर्देशात्, स्पष्टरूपेण भिन्नरूपेण उपपादनात् इत्यादिषु उक्तम्। य आत्मनि तिष्ठन्यस्य आत्मा शरीरम् इति प्रत्यगात्मनः आत्मत्वं परस्य ब्रह्मणः तत्तु श्रुतमेव। यस्य आत्मा शरीरम् इत्यादि अन्तर्यामि ब्राह्मणे एतत् परं ब्रह्म अखिलेयप्रत्यनीकं परं ब्रह्म प्रत्यगात्मनः आत्मा इति तु स्पष्टरूपेण व्यक्तमेव भवति। सूत्रार्थस्तु पुरुषार्थः, अतः पुरुषार्थः परमपुरुषार्थः ब्रह्मप्राप्तिः, अतः विद्यातः कुतः शब्दात् ब्रह्मविदाप्नोति परं ब्रह्मवेद ब्रह्मैव भवति इत्यादि शब्दात् इति बादरायणः मन्यते। नाम बादरायणस्य अयं सिद्धान्तः। यतोहि अग्रे जैमिनिः इत्यादीनामपि अभिप्रायः समायाति, अतः बादरायणः मन्यते इत्येवं रूपेण स्पष्टरूपेण उपपादितम्। तदग्रे अग्रिमे वर्गे आलोकयामः। शेषत्वात् पुरुषार्थवादो यथान्येष्विति जैमिनिः अत्रैव आगतम्।